श्री गुरुभ्यो नमः हरि ओम। श्रीमद् भागवतम कैंटो 10 द समम बोनम चैप्टर 66 पौंड्रक द फॉल्स वासुदेव। शुक उवाच नंदव्रजं गते रामे खरुषाधिपतिर्नृप वासुदेवोऽहमित्यज्ञो धूतं कृष्णाय प्राहिणोत् त्वं वासुदेवो भगवान् अवतीर्णो जगत्पतिः इति प्रस्थोपितो बालैर्मेन आत्मानमच्युतं भूतं च प्राहिणोन्मन्दः कृष्णाय व्यक्तवर्त्मने द्वारकायां यता बालो नृपो बालकृतो बुधः भूतस्तु द्वारकां येत्य सभायाम् आस्थितं प्रभुं कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत् वासुदेवोऽवतीर्णोऽहं एक एव न चापरः भूतानाम् अनुकम्पार्तं त्वं तु मिथ्याभिधां त्यज यानि त्वम् अस्मचिह्नानि मौढ्याद्बिभर्षि सात्वत त्यक्त्वा हि मां त्वं शरणं नो चेत् देहि ममाहवम्। श्रीशुक उवाच खत्तनं तत् उपाकर्ण्य पौण्ड्रकस्याल्पमेधसः उग्रसेनादयः सव्या उच्चकैर्जहसुस्तदा उवाच धूतं भगवान् परिहासकताम् अनु उत्स्रक्ष्ये मूढचिह्नानि यैस्त्वं एवं विकत्तसे मुखं तदपिदायाज्ञ खङ्कगृद्रभटैर्वृतः शयिष्यसे हतस्तत्र भविता शरणं शूनाम् इति धूतस्तमाक्षेपं स्वामिने सर्वमाहरत् कृष्णोऽपि रतमास्ताय काशीम् उपजगामः पौण्ड्रकोऽपि तदुद्योगम् उपलभ्य महारतः अक्षौहिणीभ्यां संयुक्तो निश्चक्रामपुराद्रुतं तस्य काशीपतिर्मित्रं पार्ष्णिग्राहोऽन्वयान्नृप अक्षौहिणीभिस्त्रिसुभिरपश्यत् पौण्ड्रकं हरिः शङ्कार्यसि गदा शार्ङ्ग श्रीवत्साद्युपलक्षितं बिभ्राणं कौस्तुभमणिं वनमाला विभूषितं कौशेयवाससीपीते वसानं गरुडध्वजम् अमूल्यमौल्याभरणं स्फुरन्मकरकुण्डलं दृष्ट्वा तमात्मनस्तुल्यम् वेषं कृत्रिममास्थितं यथा नटं रङ्गगतं विजहासवृषं हरिः शूलैर्गदाभिपरिगैः शत्रुष्टिप्रासतोमरैः असिविपट्टिशैर्बाणैः प्राहरन् अरयो हरिम्
कृष्णस्तु तत्पौण्ड्रककाशीराजयोर् बलं गजस्यन्दनबाजिपत्तिमत् गदासि चक्रेषु बिरार्दयद्भृशम् यतायुगान्ते हुतबुक्पृथक् प्रजाः आयोदनं तद्रतबाजिकुञ्जर विपत्खरोष्ट्रैरणावकण्डितैः बबौचितं मोदवहं मनस्विनाम् आक्रीडनं भूतपतेर्इवोल्बणम् अतः पौण्ड्रकं शौरिर् भोभो पौण्ड्रक यद्भवान् धूतवाक्येन मामाह तान्यस्त्रञ्युत्सृजामि ते त्याज इष्ये विदानं मे यद्वयाज्ञमृषा धृतम् व्रजामि शरणं तेद्य यदि नेच्छामि संयुगम् इति क्षिप्त्वा श्रितैर्बाणैर्विरतीकृत्य पौण्ड्रकम् शिरोवृश्चद्व्रताङ्गेन वज्रेणेन्द्रो यथा गिरेः तथा काशीपते काया च चिर उत्कृत्य पत्रिभिः न्यपातयत्काशीपुर्यां पद्मकोशम् इवानिलः एवं मत्सरिणं हत्वा पौण्ड्रकं ससखं हरिः द्वारकाम् आविशत्सिद्धैर्घीयमानकतामृतः स नित्यं भगवद्ध्यान प्रत्वस्ता किल बन्धनः बिभ्राणश्च हरे राजन् स्वरूपं तन्मयो भवद् शिरःपतितमालोक्य राजद्वारे स कुण्डलम् किम् इदं कस्य वा वक्त्रम् इति संशिशिरे जनाः राज्ञः काशीपतेर्ज्ञात्वा महिष्यपुत्रबान्धवाः पौराश्च हाहता राजन् नातनातेति प्रारुदन् सुदक्षिणस्तस्य सुतः कृत्वा संस्थापितिं पतेः निहत्य पितृहन्तारं यस्यां यपचितिं पितुः इत्यात्मनाभिसन्धाय सोपाद्यायो महेश्वरं सुदक्षिणोर्चयाम् आस परमेण समाधिना प्रीतो विमुक्ते भगवांस्तस्मै वरमदात् विभुः पितृहन्तृवदोपायं सवप्रे वरमीप्सितं दक्षिणाग्निं परिचर ब्राह्मणै सममृत्विजम् अभिचारविदानेन सचाग्निप्रमतैर्वृतः साधयिष्यति सङ्कल्पम् अब्रह्मण्ये प्रयोजितः इत्याधिष्ठस्तता चक्रे कृष्णायाभिचरन् प्रति ततोऽग्निर्उत्थितः कुण्डान् मूर्तिमान् अतिभीषणः तप्तताम्रशिकाश्मश्रुर् अङ्गारोद्गारिलोचनः धंष्ट्रोग्रभ्रुकुटीदण्ड खटोरास्य स्वजिह्वया आलिहन् सृक्मणी नग्नो विदुन्वंस्त्रिशिकं ज्वलत् पद्भ्यां तालप्रमाणाभ्यां कम्पयन् अवनीतलम् सोऽप्यदावद्वृतो भूतैर्द्वारकां प्रदहन् दिशः तमाभिचारदहनम् आयान्तं द्वारकौकसः विलोक्य तत्र सुसर्वे
वनदाहे मृगायता अक्षै सभायां क्रीडन्तं भगवन्तं भयातुराः त्राहि त्राहि त्रिलोकेश वह्ने प्रदहत पुरम् श्रुत्वा तज्जन वैक्लव्यं दृष्ट्वा स्वानां च सात्वसं शरण्यः सम्प्रहस्याः मा वैष्टेत्यवितास्म्यहम् सर्वस्यान्तर्बहिः साक्षी कृत्यां माहेश्वरीं विभुः विज्ञाय तद्विगातार्थम् पार्श्वस्थं चक्रमादिशत् तत्सूर्यकोटिप्रतिमं सुदर्शनम् झाज्वल्यमानं प्रलयानलप्रभम् स्वतेजसाकं ककुभोतरोदसी चक्रं मुकुन्दास्त्रम् अथाग्निम् आर्दयत् कृत्यानलप्रतिहतः सरतान्गपाणेरस्त्रौ जसासनृपभग्नमुको निवृत्तः वाराणसीं परिसमेत्य सुदक्षिणं तम् सर्विग्जनं समदहत् स्वकृतो विचारः चक्रं च विष्णोस्तदनुप्रविष्टम् वाराणसीं शाट्टसबालयापणां सगोपुराट्टालककोष्ठसङ्कुलां सकोशहस्त्यश्वरथान्नशालिनीं दग्ध्वा वाराणसीं सर्वां विष्णोश्चक्रं सुदर्शनम् भूय पार्श्वम् उपातिष्ठत् कृष्णस्याक्लिष्टकर्मणः ययेनं श्रावयेन्मर्त्य उत्तमश्लोकविक्रमम् समाहितो वा शृणुयात् सर्वपापै प्रमुच्यते हरिः ॐ तत्सत्।